एते सहस्रमधिकम्पाकामृत्योर्मध्यायहन्तरे यज्ञस्य वायुदाकर्तामयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा अपमृत्युमपक्षुधम् अपेकस्य पतञ्जलि अथानो अष्ट आवः राजस्फोटकं सहस्रिणम् एते सहस्राधिकम्पाकाः मृत्योर्मध्यायहन्तरे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा गौरीरविमाय त्रिलानि कक्षति एकपदे द्विपदे चतुष्पदे अष्टापदे नवपदे बभूवति सहस्राक्षरापरमे यौवन् अस्मिन् कलशे महागौरी समेत महामृत्युञ्जयं ध्यायामि आवाहयामि ब्रह्मा विष्णु महेश प्राप्त చేసుకోండి చెప్పండి सरस्वती नमस्तुभ्यं वरदे कामरूपिणी पूजा आरम्भं करिष्यामि सिद्धिः भवतु मे सदा नमो ब्रह्मण्य देवाय गोब्राह्मण हिताय च जगत् हिताय कृष्णाय गोविन्दाय नमो नमः नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र कथाहस्ते महालक्ष्मी नमोस्तुते कल्याणाद्भुत गात्राय कामितार्थ प्रदायिने श्रीमत् वेङ्कटनाथाय श्रीनिवासाय मङ्गलं सर्वमङ्गल माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते शिवं शान्तं जगन्नाथं लोकानुग्रह कारणं शिवम् एकं परं वन्दे शिकाराय नमो नमः वाहनं वृषभोजस्य वासुकिः कण्ठभूषणं वाणी शक्ति हरं वन्दे वकाराय नमो नमः ब्रह्मविष्णुमहेश्वरनि प्रार्थించుకోండి ओम प्रणव देवी सरस्वती दासे धरिराजनीमती नीलामृत्रियवत् ब्रह्मविज्ञानं प्रथमं पुरस्तात् वेनावः सर्वधैयापमा अस्य स्थास्तवश्चयोर्नवतश्चरिवः सत्समिरजत उदापनं त्वयप्रतीरावनतारापकृता अक्राकथाय सत्यानि जानते वत्रैका लक्ष्मीनिहितादिदासी इदं विष्णुरुचक्रमे त्रेधानदेवदं समूढमस्य रागं सुरे विष्णोरनाथमतिविष्णोः पृष्ठमतिविष्णोस्तत्रये विष्णोद्योगे विष्णोर्ध्रुवमति वैष्णवमतिष्ठवे स्वा गौरीरविमाजदानि कक्षत्येकपदे द्विपदे चतुष्पदे अष्टापदे नवपदे बभूवति सहस्राक्षरापरमेभ्यो मन् तद्रुद्राय प्रदेवते नेहुत्तमाय दव्यते भोगे वसन्तमकं हृदे सपत्नी समेत ब्रह्मविष्णुमहेश्वर देवताः ध्यायामि आवाहयामि పెట్టుకోండి రామచంద్ర స్వామిని ప్రార్థన చేసుకోండి చెప్పండి రామాయ రామభద్రాయ రామచంద్రాయ దేవతే రఘునాథాయ नाथाय सीतायाः पतये नमः मनोजवं मारुत तुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानर यूथमुख्यं श्रीरामदूतं शिरसा नमामि रामचंद्रस्वामिनि प्रार्थना చేసుకునేది ओम दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् जनकात्मजाय विद्महे रामप्रियाय धीमहि तन्नः सीताः प्रचोदयात् ओम दाशरथाय विद्महे रामानुजाय धीमहि तन्नो लक्ष्मणः प्रचोदयात् दाशरथाय विद्महे रामानुजाय धीमहि तन्नो भरतः प्रचोदयात् दाशरथाय विद्महे रामानुजाय धीमहि तन्नः शत्रुघ्नः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् सीता लक्ष्मण हनुमत्समेत श्री कोदण्डरामस्वामी देवताभ्यो नमः आवाहयामि మార్కండేయ
महाभाग सप्त कल्पांत जीविनः आयुः आरोग्यम् ऐश्वर्यं देहि मे मुनिपुंगव नक्षत्र आयुः देवताभ्यो नमो नमः जय प्रार्थना చేసుకోండి ఓం అన్నః పాదపత్రికాః నక్షత్రం దేవవింద్రియం జమాతా విచక్షణం అవిరాజం చుహోతన యస్య భాంకరశ్మయో యస్య కేతవః యస్యేమా విశ్వాభువనాని సర్వాః సకృత్తికా ప్రవిసంపతానః అగ్నో దేవస్సు విదేదధాతు अपपात्मानं हरणीयद्धरन्तो सत्यमो राजा भगवान् वितष्टां लोकस्य राजा महतो महान् हि सुगन्धः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे महे विराजाः यस्मिन् येन वक्षुषन्तु देवाः उदसे कृतं हविषा यजाम अपपात्मानं हरणीयद्धरन्तु ॐ आयुष्टे विश्वतो दलभयमत्यदधैर्यः पुनस्ते प्राणायति पराजक्ष्मकं सुरामिते आविर्दाग्ने हविषोदुषानो भगवतीको हृदयो निवेधि हृदं हि सुतानुपचारुद्रव्यं देवपुत्रवदरक्षकादिवं रक्षितदेवताः आयुर्देवताः ध्यायामि आवाहयामि शरणागत दीनार्थ हरित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः अम्मवारी पेरु ग्रामदेवता विरूपाक्षम्म देव्यै नमः आवाहयामि कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् आवाहयामि स्थापयामि पूजयामि ॐ आवाहित इंद्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः दुर्गायै नमः गणपतये नमः क्षेत्रपालकाय नमः अभयंकराय नमः वास्तुपुरुषाय नमः मृत्युंजयाय नमः श्रियै नमः ऊर्ध्वपुरुषाय नमः पृथिव्यै नमः अनेकने प्रार्थించుకోండి ఇంద్రం గోష్ఠవస్త్రహవామహేంద్రేభ్యః అస్మాకమస్తు కేవలః కమీషానం జగతస్తస్పదం జయంతితమవతే భూమహే వజం పూషారవిధావేదకామకర్వృద్ధే రక్షితావరుద్ధస్తయే జాతవేదతే పునవాసోమవరాతి యతోనితః వివేదః సమః పరిషదు దుర్గా విశ్వానాది రసంసంగులితాత్యగ్నిః గణానాన్వా గణపతిం హవామహే కవిం కవీనామోమస్రవత్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పదః నశ్వంతన్నో చిరస్యరతాపనం క్షేత్రస్య వినాయకం హృదయే హృదయామపి రామశ్వం కోటిప్రమాణో మృణాదీకృతే యత ఇంద్రభయామహే తతో నో అభయం కృతి మధ్యవంశక్తిదవతన్న ఊతయే విద్యుతో మృతోజహి वास्तोष्पते वृजानी कृत्वान् समावेशो अमीवो भवानः यद्वेमहे तदन्नो वितस्प्रसन्नदेशुष्टिपदेशं चतुष्पदे गन्धद्वारान्तुरादर्शानित्यपुष्टान्तरेश्वरीम् ईश्वरीं सर्वभूतानां कालिहोगत्वये श्रियम् अग्निरुद्रामेहना पर्वतासो वृत्रहत्ये फलभूतो सुदोषाः विश्वं तते स्वदे भाइवज्रेन्द्रज्येष्ठा अस्माकमन्तु देवाः स्योरापृथिविफला लक्षणादेशनि विद्धानशर्म तत्रथाः इंद्रादि अष्टदिक्पालक देवताभ्यो नमो नमः आवाहयामि आवाहित प्रकाशदेवताभ्यो नमः ओम आवाहितदेवताभ्यो नमः అందులో కట్టంలో పోతుంది